श्रीपार्वतीस्तोत्रम्। जानकी उवाच। शक्तिस्वरूपे सर्वेषां सर्वाधारे गुणाश्रये सदा शङ्करयुक्ते च पतिं देहि नमोऽस्तु ते। सृष्टिस्थित्यन्तरूपेण सृष्टिस्थित्यन्तरूपिणी सृष्टिस्थित्यन्तबीजानां बीजरूपे नमोऽस्तु ते। हे गौरी पतिर्मर्मज्ञे पतिव्रतपरायणे पतिव्रते पतिरते पतिं देहि नमोऽस्तु ते। सर्वमङ्गलमाङ्गल्ये सर्वमङ्गलसंयुते सर्वमङ्गलबीजे च नमस्ते सर्वमङ्गले। सर्वप्रिये सर्वबीजे सर्व अशुभविनाशिनी सर्वेशे सर्वजनके नमस्ते शङ्करप्रिये। परमात्मस्वरूपे च नित्यरूपे सनातनी साकारे च निराकारे सर्वरूपे नमोऽस्तु ते। क्षुत्तृष्णेच्छया दया श्रद्धा निद्रा तन्द्रा स्मृते क्षमा एतास्तौ कलाः सर्वाः नारायणी नमोऽस्तु ते। लज्जा मेधा तुष्टिपुष्टि शान्ति सम्पत्तिवृद्धयः एतास्त्वकलाः सर्वाः सर्वरूपे नमोऽस्तु ते। दृष्टादृष्टस्वरूपे च तयोर्बीजफलप्रदे सर्वान्निर्वचनीये च महामाये नमोऽस्तु ते। शिवे शङ्करसौभाग्ययुक्ते सौभाग्यदायिनी हरिं कान्तं च सौभाग्यं देहि देवी नमोऽस्तु ते। स्तोत्रणानेन या स्तुत्वा समाप्तिदिवसे शिवां नमन्ति परया भक्त्या ता लभन्ति हरिं पतिम्। इह कान्तसुखं भुक्त्वा पतिं प्राप्य परात्परं दिव्यं चन्दनमारुह्य यान्त्यन्ते कृष्णसन्निधिं। शक्तिस्वरूपे सर्वेषां सर्वाधारे गुणाश्रये सदा शङ्करयुक्ते च पतिं देहि नमोऽस्तु ते। सृष्टिस्थित्यन्तरूपेण सृष्टिस्थित्यन्तरूपिणी सृष्टिस्थित्यन्तबीजानां बीजरूपे नमोऽस्तु ते। हे गौरी पतिर्मर्मज्ञे पतिव्रतपरायणे पतिव्रते पतिरते पतिं देहि नमोऽस्तु ते। सर्वमङ्गलमाङ्गल्ये सर्वमङ्गलसंयुते सर्वमङ्गलबीजे च नमस्ते सर्वमङ्गले। सर्वप्रिये सर्वबीजे सर्व अशुभविनाशिनी सर्वेशे सर्वजनके नमस्ते शङ्करप्रिये। परमात्मस्वरूपे च नित्यरूपे सनातनी साकारे च निराकारे सर्वरूपे नमोऽस्तु ते। क्षुत्तृष्णेच्छया दया श्रद्धा निद्रा तन्द्रा स्मृते क्षमा एतास्तौ कलाः सर्वाः नारायणी नमोऽस्तु ते। लज्जा मेधा तुष्टिपुष्टि शान्ति सम्पत्तिवृद्धयः एतास्त्वकलाः सर्वाः सर्वरूपे नमोऽस्तु ते। दृष्टादृष्टस्वरूपे च तयोर्बीजफलप्रदे सर्वान्निर्वचनीये च महामाये नमोऽस्तु ते। शिवे शङ्करसौभाग्ययुक्ते सौभाग्यदायिनी हरिं कान्तं च सौभाग्यं देहि देवी नमोऽस्तु ते। स्तोत्रणानेन या स्तुत्वा समाप्तिदिवसे शिवां नमन्ति परया भक्त्या ता लभन्ति हरिं पतिम्। इह कान्तसुखं भुक्त्वा पतिं प्राप्य परात्परं दिव्यं चन्दनमारुह्य यान्त्यन्ते कृष्णसन्निधिं। शक्तिस्वरूपे सर्वेषां सर्वाधारे गुणाश्रये सदा शङ्करयुक्ते च पतिं देहि नमोऽस्तु ते। सृष्टिस्थित्यन्तरूपेण सृष्टिस्थित्यन्तरूपिणी सृष्टिस्थित्यन्तबीजानां बीजरूपे नमोऽस्तु ते। हे गौरी पतिर्मर्मज्ञे पतिव्रतपरायणे पतिव्रते पतिरते पतिं देहि नमोऽस्तु ते। सर्वमङ्गलमाङ्गल्ये सर्वमङ्गलसंयुते सर्वमङ्गलबीजे च नमस्ते सर्वमङ्गले। सर्वप्रिये सर्वबीजे सर्व अशुभविनाशिनी सर्वेशे सर्वजनके नमस्ते शङ्करप्रिये। परमात्मस्वरूपे च नित्यरूपे सनातनी साकारे च निराकारे सर्वरूपे नमोऽस्तु ते। क्षुत्तृष्णेच्छया दया श्रद्धा निद्रा तन्द्रा स्मृते क्षमा एतास्तौ कलाः सर्वाः नारायणी नमोऽस्तु ते। लज्जा मेधा तुष्टिपुष्टि शान्ति सम्पत्तिवृद्धयः एतास्तौ
त्वकलाः सर्वाः सर्वरूपे नमोऽस्तु ते दृष्टादृष्टस्वरूपे च तयोर्बीजफलप्रदे सर्वान्निर्वचनीये च महामाये नमोऽस्तु ते शिवे शङ्करसौभाग्ययुक्ते सौभाग्यदायिनि हरिं कान्तं च सौभाग्यं देहि देवी नमोऽस्तु ते स्तोत्रणानेन या स्तुत्वा समाप्तिदिवसे शिवां नमन्ति परया भक्त्या ता लभन्ति हरिं पतिम् इह कान्तसुखं भुक्त्वा पतिं प्राप्य परात्परं दिव्यं चन्दनमारुह्य यान्त्यन्ते कृष्णसन्निधिं शक्तिस्वरूपे सर्वेषां सर्वाधारे गुणाश्रये सदा शङ्करयुक्ते च पतिं देहि नमोऽस्तु ते सृष्टिस्थित्यन्तरूपेण सृष्टिस्थित्यन्तरूपिणी सृष्टिस्थित्यन्तबीजानां बीजरूपे नमोऽस्तु ते हे गौरी पतिर्मर्मज्ञे पतिव्रतपरायणे पतिव्रते पतिरते पतिं देहि नमोऽस्तु ते सर्वमङ्गलमाङ्गल्ये सर्वमङ्गलसंयुते सर्वमङ्गलबीजे च नमस्ते सर्वमङ्गले सर्वप्रिये सर्वबीजे सर्व अशुभविनाशिनी सर्वेशे सर्वजनके नमस्ते शङ्करप्रिये परमात्मस्वरूपे च नित्यरूपे सनातनी साकारे च निराकारे सर्वरूपे नमोऽस्तु ते क्षुत्तृष्णेच्छया दया श्रद्धा निद्रा तन्द्रा स्मृते क्षमा एतास्तौ कलाः सर्वाः नारायणी नमोऽस्तु ते लज्जा मेधा तुष्टिपुष्टि शान्ति सम्पत्तिवृद्धयः एतास्त्वकलाः सर्वाः सर्वरूपे नमोऽस्तु ते दृष्टादृष्टस्वरूपे च तयोर्बीजफलप्रदे सर्वान्निर्वचनीये च महामाये नमोऽस्तु ते शिवे शङ्करसौभाग्ययुक्ते सौभाग्यदायिनि हरिं कान्तं च सौभाग्यं देहि देवी नमोऽस्तु ते स्तोत्रणानेन या स्तुत्वा समाप्तिदिवसे शिवां नमन्ति परया भक्त्या ता लभन्ति हरिं पतिम् इह कान्तसुखं भुक्त्वा पतिं प्राप्य परात्परं दिव्यं चन्दनमारुह्य यान्त्यन्ते कृष्णसन्निधिं शक्तिस्वरूपे सर्वेषां सर्वाधारे गुणाश्रये सदा शङ्करयुक्ते च पतिं देहि नमोऽस्तु ते सृष्टिस्थित्यन्तरूपेण सृष्टिस्थित्यन्तरूपिणी सृष्टिस्थित्यन्तबीजानां बीजरूपे नमोऽस्तु ते हे गौरी पतिर्मर्मज्ञे पतिव्रतपरायणे पतिव्रते पतिरते पतिं देहि नमोऽस्तु ते सर्वमङ्गलमाङ्गल्ये सर्वमङ्गलसंयुते सर्वमङ्गलबीजे च नमस्ते सर्वमङ्गले सर्वप्रिये सर्वबीजे सर्व अशुभविनाशिनी सर्वेशे सर्वजनके नमस्ते शङ्करप्रिये परमात्मस्वरूपे च नित्यरूपे सनातनी साकारे च निराकारे सर्वरूपे नमोऽस्तु ते क्षुत्तृष्णेच्छया दया श्रद्धा निद्रा तन्द्रा स्मृते क्षमा एतास्तौ कलाः सर्वाः नारायणी नमोऽस्तु ते लज्जा मेधा तुष्टिपुष्टि शान्ति सम्पत्तिवृद्धयः एतास्त्वकलाः सर्वाः सर्वरूपे नमोऽस्तु ते दृष्टादृष्टस्वरूपे च तयोर्बीजफलप्रदे सर्वान्निर्वचनीये च महामाये नमोऽस्तु ते शिवे शङ्करसौभाग्ययुक्ते सौभाग्यदायिनि हरिं कान्तं च सौभाग्यं देहि देवी नमोऽस्तु ते स्तोत्रणानेन या स्तुत्वा समाप्तिदिवसे शिवां नमन्ति परया भक्त्या ता लभन्ति हरिं पतिम् इह कान्तसुखं भुक्त्वा पतिं प्राप्य परात्परं दिव्यं चन्दनमारुह्य यान्त्यन्ते कृष्णसन्निधिं शक्तिस्वरूपे सर्वेषां सर्वाधारे गुणाश्रये सदा शङ्करयुक्ते च पतिं देहि नमोऽस्तु ते सृष्टिस्थित्यन्तरूपेण सृष्टिस्थित्यन्तरूपिणी सृष्टिस्थित्यन्तबीजानां बीजरूपे नमोऽस्तु ते हे गौरी पतिर्मर्मज्ञे पतिव्रतपरायणे पतिव्रते पतिरते पतिं देहि नमोऽस्तु ते सर्वमङ्गलमाङ्गल्ये सर्वमङ्गलसंयुते सर्वमङ्गलबीजे च
नमस्ते सर्वमंगले सर्वप्रिये सर्वबीजे सर्व अशुभ विनाशिनी सर्वेशे सर्वजनके नमस्ते शंकरप्रिये परमात्मस्वरूपे च नित्यरूपे सनातनी साकारे च निराकारे सर्वरूपे नमोस्तुते क्षुत्तृष्णेच्छया दया श्रद्धा निद्रा तन्द्रा स्मृते क्षमा एतास्तौ कलाः सर्वाः नारायणी नमोस्तुते लज्जा मेधा तुष्टिपुष्टि शान्ति सम्पत्ति वृद्धयः एतास्त्वकलाः सर्वाः सर्वरूपे नमोस्तुते दृष्टा दृष्टस्वरूपे च तयोर्बीजफलप्रदे सर्वान्निर्वचनीये च महामाये नमोस्तुते शिवे शंकर सौभाग्य युक्ते सौभाग्यदायिनी हरिं कान्तं च सौभाग्यं देहि देवी नमोस्तुते स्तोत्रणानेन या स्तुत्वा समाप्ति दिवसे शिवां नमन्ति परया भक्त्या ता लभन्ति हरिं पतिम् इह कान्तसुखं भुक्त्वा पतिं प्राप्य परात्परं दिव्यं चन्दनमारुह्य यान्त्यन्ते कृष्णसन्निधिं शक्तिस्वरूपे सर्वेषां सर्वाधारे गुणाश्रये सदा शंकरयुक्ते च पतिं देहि नमोस्तुते सृष्टिस्थित्यन्तरूपेण सृष्टिस्थित्यन्तरूपिणी सृष्टिस्थित्यन्तबीजानां बीजरूपे नमोस्तुते हे गौरी पतिर्मर्मज्ञे पतिव्रतपरायणे पतिव्रते पतिरते पतिं देहि नमोस्तुते सर्वमङ्गलमाङ्गल्ये सर्वमङ्गलसंयुते सर्वमङ्गलबीजे च नमस्ते सर्वमंगले सर्वप्रिये सर्वबीजे सर्व अशुभ विनाशिनी सर्वेशे सर्वजनके नमस्ते शंकरप्रिये परमात्मस्वरूपे च नित्यरूपे सनातनी साकारे च निराकारे सर्वरूपे नमोस्तुते क्षुत्तृष्णेच्छया दया श्रद्धा निद्रा तन्द्रा स्मृते क्षमा एतास्तौ कलाः सर्वाः नारायणी नमोस्तुते लज्जा मेधा तुष्टिपुष्टि शान्ति सम्पत्ति वृद्धयः एतास्त्वकलाः सर्वाः सर्वरूपे नमोस्तुते दृष्टा दृष्टस्वरूपे च तयोर्बीजफलप्रदे सर्वान्निर्वचनीये च महामाये नमोस्तुते शिवे शंकर सौभाग्य युक्ते सौभाग्यदायिनी हरिं कान्तं च सौभाग्यं देहि देवी नमोस्तुते स्तोत्रणानेन या स्तुत्वा समाप्ति दिवसे शिवां नमन्ति परया भक्त्या ता लभन्ति हरिं पतिम् इह कान्तसुखं भुक्त्वा पतिं प्राप्य परात्परं दिव्यं चन्दनमारुह्य यान्त्यन्ते कृष्णसन्निधिं शक्तिस्वरूपे सर्वेषां सर्वाधारे गुणाश्रये सदा शंकरयुक्ते च पतिं देहि नमोस्तुते सृष्टिस्थित्यन्तरूपेण सृष्टिस्थित्यन्तरूपिणी सृष्टिस्थित्यन्तबीजानां बीजरूपे नमोस्तुते हे गौरी पतिर्मर्मज्ञे पतिव्रतपरायणे पतिव्रते पतिरते पतिं देहि नमोस्तुते सर्वमङ्गलमाङ्गल्ये सर्वमङ्गलसंयुते सर्वमङ्गलबीजे च नमस्ते सर्वमंगले सर्वप्रिये सर्वबीजे सर्व अशुभ विनाशिनी सर्वेशे सर्वजनके नमस्ते शंकरप्रिये परमात्मस्वरूपे च नित्यरूपे सनातनी साकारे च निराकारे सर्वरूपे नमोस्तुते क्षुत्तृष्णेच्छया दया श्रद्धा निद्रा तन्द्रा स्मृते क्षमा एतास्तौ कलाः सर्वाः नारायणी नमोस्तुते लज्जा मेधा तुष्टिपुष्टि शान्ति सम्पत्ति वृद्धयः एतास्त्वकलाः सर्वाः सर्वरूपे नमोस्तुते दृष्टा दृष्टस्वरूपे च तयोर्बीजफलप्रदे सर्वान्निर्वचनीये च महामाये नमोस्तुते शिवे शंकर सौभाग्य युक्ते सौभाग्यदायिनी हरिं कान्तं च सौभाग्यं देहि देवी नमोस्तुते स्तोत्रणानेन या स्तुत्वा समाप्ति दिवसे शिवां नमन्ति परया भक्त्या ता लभन्ति हरिं पतिम् इह कान्तसुखं भुक्त्वा पतिं प्राप्य परात्परं दिव्यं चन्दनमारुह्य यान्त्यन्ते कृष्णसन्निधिं
शक्तिस्वरूपे सर्वेषां सर्वाधारे गुणाश्रये सदा शङ्करयुक्ते च पतिं देहि नमोऽस्तु ते। सृष्टिस्थित्यन्तरूपेण सृष्टिस्थित्यन्तरूपिणी सृष्टिस्थित्यन्तबीजानां बीजरूपे नमोऽस्तु ते। हे गौरी पतिर्मर्मज्ञे पतिव्रतपरायणे पतिव्रते पतिरते पतिं देहि नमोऽस्तु ते। सर्वमङ्गलमाङ्गल्ये सर्वमङ्गलसंयुते सर्वमङ्गलबीजे च नमस्ते सर्वमङ्गले। सर्वप्रिये सर्वबीजे सर्व अशुभविनाशिनी सर्वेशे सर्वजनके नमस्ते शङ्करप्रिये। परमात्मस्वरूपे च नित्यरूपे सनातनी साकारे च निराकारे सर्वरूपे नमोऽस्तु ते। क्षुत्तृष्णेच्छया दया श्रद्धा निद्रा तन्द्रा स्मृते क्षमा एतास्तौ कलाः सर्वाः नारायणी नमोऽस्तु ते। लज्जा मेधा तुष्टिपुष्टि शान्ति सम्पत्तिवृद्धयः एतास्त्वकलाः सर्वाः सर्वरूपे नमोऽस्तु ते। दृष्टा दृष्टस्वरूपे च तयोर्बीजफलप्रदे सर्वान्निर्वचनीये च महामाये नमोऽस्तु ते। शिवे शङ्करसौभाग्ययुक्ते सौभाग्यदायिनी हरिं कान्तं च सौभाग्यं देहि देवी नमोऽस्तु ते। स्तोत्रणानेन या स्तुत्वा समाप्तिदिवसे शिवां नमन्ति परया भक्त्या ता लभन्ति हरिं पतिम्। इह कान्तसुखं भुक्त्वा पतिं प्राप्य वरात् परं दिव्यं चन्दनमारुह्य यान्त्यन्ते कृष्णसन्निधिं। शक्तिस्वरूपे सर्वेषां सर्वाधारे गुणाश्रये सदा शङ्करयुक्ते च पतिं देहि नमोऽस्तु ते। सृष्टिस्थित्यन्तरूपेण सृष्टिस्थित्यन्तरूपिणी सृष्टिस्थित्यन्तबीजानां बीजरूपे नमोऽस्तु ते। हे गौरी पतिर्मर्मज्ञे पतिव्रतपरायणे पतिव्रते पतिरते पतिं देहि नमोऽस्तु ते। सर्वमङ्गलमाङ्गल्ये सर्वमङ्गलसंयुते सर्वमङ्गलबीजे च नमस्ते सर्वमङ्गले। सर्वप्रिये सर्वबीजे सर्व अशुभविनाशिनी सर्वेशे सर्वजनके नमस्ते शङ्करप्रिये। परमात्मस्वरूपे च नित्यरूपे सनातनी साकारे च निराकारे सर्वरूपे नमोऽस्तु ते। क्षुत्तृष्णेच्छया दया श्रद्धा निद्रा तन्द्रा स्मृते क्षमा एतास्तौ कलाः सर्वाः नारायणी नमोऽस्तु ते। लज्जा मेधा तुष्टिपुष्टि शान्ति सम्पत्तिवृद्धयः एतास्त्वकलाः सर्वाः सर्वरूपे नमोऽस्तु ते। दृष्टा दृष्टस्वरूपे च तयोर्बीजफलप्रदे सर्वान्निर्वचनीये च महामाये नमोऽस्तु ते। शिवे शङ्करसौभाग्ययुक्ते सौभाग्यदायिनी हरिं कान्तं च सौभाग्यं देहि देवी नमोऽस्तु ते। स्तोत्रणानेन या स्तुत्वा समाप्तिदिवसे शिवां नमन्ति परया भक्त्या ता लभन्ति हरिं पतिम्। इह कान्तसुखं भुक्त्वा पतिं प्राप्य वरात् परं दिव्यं चन्दनमारुह्य यान्त्यन्ते कृष्णसन्निधिं। शक्तिस्वरूपे सर्वेषां सर्वाधारे गुणाश्रये सदा शङ्करयुक्ते च पतिं देहि नमोऽस्तु ते। सृष्टिस्थित्यन्तरूपेण सृष्टिस्थित्यन्तरूपिणी सृष्टिस्थित्यन्तबीजानां बीजरूपे नमोऽस्तु ते। हे गौरी पतिर्मर्मज्ञे पतिव्रतपरायणे पतिव्रते पतिरते पतिं देहि नमोऽस्तु ते। सर्वमङ्गलमाङ्गल्ये सर्वमङ्गलसंयुते सर्वमङ्गलबीजे च नमस्ते सर्वमङ्गले। सर्वप्रिये सर्वबीजे सर्व अशुभविनाशिनी सर्वेशे सर्वजनके नमस्ते शङ्करप्रिये। परमात्मस्वरूपे च नित्यरूपे सनातनी साकारे च निराकारे सर्वरूपे नमोऽस्तु ते। क्षुत्तृष्णेच्छया दया श्रद्धा निद्रा तन्द्रा स्मृते क्षमा एतास्तौ कलाः सर्वाः नारायणी नमोऽस्तु ते। लज्जा मेधा तुष्टिपुष्टि शान्ति सम्पत्तिवृद्धयः एतास्तौ
त्वकलाः सर्वाः सर्वरूपे नमोऽस्तु ते दृष्टादृष्टस्वरूपे च तयोर्बीजफलप्रदे सर्वान्निर्वचनीये च महामाये नमोऽस्तु ते शिवे शङ्करसौभाग्ययुक्ते सौभाग्यदायिनि हरिं कान्तं च सौभाग्यं देहि देवी नमोऽस्तु ते स्तोत्रणानेन या स्तुत्वा समाप्तिदिवसे शिवां नमन्ति परया भक्त्या ता लभन्ति हरिं पतिम् इह कान्तसुखं भुक्त्वा पतिं प्राप्य परात्परं दिव्यं चन्दनमारुह्य यान्त्यन्ते कृष्णसन्निधिं शक्तिस्वरूपे सर्वेषां सर्वाधारे गुणाश्रये सदा शङ्करयुक्ते च पतिं देहि नमोऽस्तु ते सृष्टिस्थित्यन्तरूपेण सृष्टिस्थित्यन्तरूपिणी सृष्टिस्थित्यन्तबीजानां बीजरूपे नमोऽस्तु ते हे गौरी पतिर्मर्मज्ञे पतिव्रतपरायणे पतिव्रते पतिरते पतिं देहि नमोऽस्तु ते सर्वमङ्गलमाङ्गल्ये सर्वमङ्गलसंयुते सर्वमङ्गलबीजे च नमस्ते सर्वमङ्गले सर्वप्रिये सर्वबीजे सर्व अशुभविनाशिनी सर्वेशे सर्वजनके नमस्ते शङ्करप्रिये परमात्मस्वरूपे च नित्यरूपे सनातनी साकारे च निराकारे सर्वरूपे नमोऽस्तु ते क्षुत्तृष्णेच्छया दया श्रद्धा निद्रा तन्द्रा स्मृते क्षमा एतास्तौ कलाः सर्वाः नारायणी नमोऽस्तु ते लज्जा मेधा तुष्टिपुष्टि शान्ति सम्पत्तिवृद्धयः एतास्त्वकलाः सर्वाः सर्वरूपे नमोऽस्तु ते दृष्टादृष्टस्वरूपे च तयोर्बीजफलप्रदे सर्वान्निर्वचनीये च महामाये नमोऽस्तु ते शिवे शङ्करसौभाग्ययुक्ते सौभाग्यदायिनि हरिं कान्तं च सौभाग्यं देहि देवी नमोऽस्तु ते स्तोत्रणानेन या स्तुत्वा समाप्तिदिवसे शिवां नमन्ति परया भक्त्या ता लभन्ति हरिं पतिम् इह कान्तसुखं भुक्त्वा पतिं प्राप्य परात्परं दिव्यं चन्दनमारुह्य यान्त्यन्ते कृष्णसन्निधिं शक्तिस्वरूपे सर्वेषां सर्वाधारे गुणाश्रये सदा शङ्करयुक्ते च पतिं देहि नमोऽस्तु ते सृष्टिस्थित्यन्तरूपेण सृष्टिस्थित्यन्तरूपिणी सृष्टिस्थित्यन्तबीजानां बीजरूपे नमोऽस्तु ते हे गौरी पतिर्मर्मज्ञे पतिव्रतपरायणे पतिव्रते पतिरते पतिं देहि नमोऽस्तु ते सर्वमङ्गलमाङ्गल्ये सर्वमङ्गलसंयुते सर्वमङ्गलबीजे च नमस्ते सर्वमङ्गले सर्वप्रिये सर्वबीजे सर्व अशुभविनाशिनी सर्वेशे सर्वजनके नमस्ते शङ्करप्रिये परमात्मस्वरूपे च नित्यरूपे सनातनी साकारे च निराकारे सर्वरूपे नमोऽस्तु ते क्षुत्तृष्णेच्छया दया श्रद्धा निद्रा तन्द्रा स्मृते क्षमा एतास्तौ कलाः सर्वाः नारायणी नमोऽस्तु ते लज्जा मेधा तुष्टिपुष्टि शान्ति सम्पत्तिवृद्धयः एतास्त्वकलाः सर्वाः सर्वरूपे नमोऽस्तु ते दृष्टादृष्टस्वरूपे च तयोर्बीजफलप्रदे सर्वान्निर्वचनीये च महामाये नमोऽस्तु ते शिवे शङ्करसौभाग्ययुक्ते सौभाग्यदायिनि हरिं कान्तं च सौभाग्यं देहि देवी नमोऽस्तु ते स्तोत्रणानेन या स्तुत्वा समाप्तिदिवसे शिवां नमन्ति परया भक्त्या ता लभन्ति हरिं पतिम् इह कान्तसुखं भुक्त्वा पतिं प्राप्य परात्परं दिव्यं चन्दनमारुह्य यान्त्यन्ते कृष्णसन्निधिं